यन्तु निबुधः पुनस्ते मयिषान् चित्तं प्रबुधामिनेशतु धाता करुणां भुवनस्य यस्पतिर्देवनो सवितारमविवादिशाहम् इमं यज्ञमश्विनो भावृहस्पतिर्देवाः पान्तु यजमानं यद्धातु उलुव्यचानो महिषः शर्म यगो सदस्मिनहवे पुरुहूतः पुरुक्षु सतः प्रजाये हर्यश्वमृगयेन्द्रमानो दीर्षो मा परागाः येन सपत्ना अपते भवन्विन्द्रान्विभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशन्मोऽग्रक्षेत्तारमधिराजमक्रण्ण अर्वाञ्चमिन्द्रममुतो हरामहे योगो सिद्धनदिकश्वदिभ्यः इमं नो यज्ञं विहवेतु तस्मास्य कुर्मो हरिवो मेदिनं त्वां देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रे शमूर्जन्तुभानाधेतुपाकस्मानुपसुष्टु तैतो अयं मुहूर्तः शुभमुहूर्तो अस्तु एतत् सुमुहूर्तकाले सूर्याजनमानां ग्रहाणाम् अत्यन्त आनुकूल्य शुभफलाप्तिरस्तु शुभमस्तु महागणपति प्रसाद सिद्धिरस्तु अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवाह अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवाह यस्परे कुण्डलीकाक्षं समाख्याभ्यन्तरश्रुतिः पुण्डरीकाक्षाय नमः आचम्य केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करगणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षराय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः पुष्पमक्षरवृत्वम् यश्चिरोनामरूपाभ्यां या देवी सर्वमङ्गलां निजो संस्मरणात् पुंसां सर्वतोदयमङ्गलं शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुधिरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेङ्घ्रयतु स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरजोभूतध्रुवाणि तन्मधुर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तुते श्री लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः स्वामी हिरण्यगर्भाभ्यां नमः सतीपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः अयं मुहूर्तः शुभमुहूर्तो अस्तु यः कल्याणలో కూర్చున్న వారందరూ ప్రాణాయామం చేయండి उत्तिष्ठन्तु फलविशाखाः एते भवभागाः एतेषामविरोधेन ब्रह्मकर्म समारभे प्राणायाम्या ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपोज्योतिरसमृतं परब्रह्मोद्भवस्तु वरुं అక్షరాలు పట్టుకొని నమస్కారం చేసుకొని మమ అనుకోండి उपात दलक्षेत्रद्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्री महाविष्णुराज्ञेय प्रवर्तमानस्य
अद्य ब्रह्मणः